प्रेयर्स ऑफ क्वीन कुंती। कुंती वाच नमस्ये पुरुषं त्वाद्यं ईश्वरं प्रकृतेः परं अलक्ष्यं सर्वभूतानां अन्तर्बहिरवस्थितं मायाजवनिकाच्छन्नम् अज्ञाधोक्षजमव्ययम् न लक्ष्यसे मूढदृशा नटो नाट्यधरो यथा तथा परमहंसानां मुनीनाम् अमलात्मनां भक्तियोगविधानार्थं कथं पश्येमहि स्त्रियः कृष्णाय वासुदेवाय देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये यथा हृषीकेशखलेन देवकी कंसेन रुद्धाति चिरं सुचार्पिता विमोचिताहं च सहात्मजा विभो त्वयैव नाथेन मुहुर्विपद्गणात् विषान्महाग्नेः पुरुषाददर्शनात् असत्सभाया वनवासकृच्छ्रतः मृधे मृधेनेकमहारथास्त्रतो द्रौण्यस्त्रतश्चास्म हरेभिरक्षताः विपदः सन्तु ताश्चस्वत्तत्र तत्र जगद्गुरो भवतो दर्शनं यत्स्यात् अपुनर्भवदर्शनं जन्मैश्वर्यश्रुतश्रीभिर्येधमानमदः पुमान् नैवार्हत्यभिधातुं वै त्वामकिञ्चन गोचरम् नमो किञ्चन वित्ताय निवृत्तगुणवृत्तये आत्मा रामाय शान्ताय कैवल्यपतये नमः मन्ये त्वां कालमीशानम् अनादिनिधनं विभुं समं चरन्तं सर्वत्र भूतानां यन्मिथः कलिः न वेद कश्चिद्भगवंश्चिकीर्षितं तवेहमानस्य ऋणां विडम्बनम् न यस्य कश्चिद्दयितोऽस्ति कर्हिचित् द्वेष्यश्च यस्मिन् विषमामतिर्नृणां जन्म कर्म च विश्वात्मन् अजस्याकर्तुरात्मनः तिर्यन् ऋषिषु यादुषु तदत्यन्तविडम्बनम् गोप्या ददे त्वयि कृतागसिदाम तावद् याते दशाश्रुकलीलाञ्जनसम्भ्रमाक्षम् वक्त्रं निनीय भयभावनया स्थितस्य सा मां विमोहयति भीरपि यद्बिभेति केचिदाहुरजं जातं पुण्यश्लोकस्य कीर्तये यदोः प्रियस्यान्ववाये मलयस्येव चन्दनम् अपरे वसुदेवस्य देवक्यां याचितोऽभ्यगात् अजस्त्वमस्य क्षेमाय वधाय च सुरद्विषाम् भारावतारणायान्ये भुवो नाव इवो दधौ सीदन्त्या भूरि भारेण जातो ह्यात्मभुवार्थितः भवेस्मिन् क्लिश्यमानानाम् अविद्या कामकर्मभिः श्रवणस्मरणार्हाणि करिष्यन् इति केचन शृण्वन्ति गायन्ति गृणन्त्यभीक्ष्णशः स्मरन्ति नन्दन्ति तवेहितं जनाः तयेव पश्यन्ति चिरेण तावकं भवप्रवाहो परमं पदाम्बुजम् अप्यद्य नस्त्वं स्वकृते हितप्रभो जिहाससि स्वित्सुहृदोऽनुजीविनः येषां न चान्यद्भवतः पदाम्बुजात् पारायणं राजसु योजितां हसाम् केवयं नाम रूपाभ्यां यदुभिः सह पाण्डवाः भवतो दर्शनं यर्हि हृषीकाणाम् इवेशितुः नेयं शोभिष्यति तत्र यथेदानीं गदाधर त्वत्पदैरङ्किता भाति स्वलक्षणविलक्षितैः इमे जनपदा स्पृद्धाः सुपक्षौषधिवीरुदः वनाद्रिणद्युदन्वन्तो ह्येधन्ते तव वीक्षितैः अथ विश्वेश विश्वात्मन् विश्वमूर्ते स्वकेषु मे
स्नेहपाशमिमं छन्दी दृढं पाण्डुषु वृष्णिषु त्वयि मे नन्य विषया मतिर्मधुपते सकृत् रतिम् उद्वहता दद्धा गंगे वोघम् उदन्वती। श्रीकृष्ण कृष्ण सख वृष्णि ऋषभावनिधृ राजन्यवंशदहना नपवर्गवीर्य गोविंद गोद्विज सुरार्ति हरावतार योगेश्वराखिलगुरो भगवन्नमस्ते। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे।